तरंगः चिद्व्योमस्फारनादरुचिविसरलसद्बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डक्रियादृक् दन्त्यास्योऽयं हठात् प्रदहतु दुरितं शक्तिजन्मा गणेशः। तत्र वादिनः शंका क्रियते वेदान्तानां विहिपरत्वेन ब्रह्मपरत्वम् अनुपपन्नम्। आदौ विधिपरत्वम् आशंकितं तस्य समाधानं जातं। वेदान्तानां विधिः शान्ततज्जलान् सज्जलान् इति शान्तोपासीत आत्मेत्येव उपासीत इत्यादि वचोभिः तत्र विधानं वर्तते। विधिलिङ्गं विधिलिङ्गपदेभ्यः वाक्येभ्यः तत्र विधिपरत्वं स्पष्टं। तो विधिपरत्वे सति अपि ब्रह्मपरत्वम् अनुपपन्नम्। विधिपरत्वेन ब्रह्मपरत्वम् अनुपपन्नं नाम ब्रह्मपरत्वे विधिपरत्वं हेतुः न भवति। कथम्? जी स्वामी। अमित्रणाय इदानीं अहं केवलं श्रोतुं शक्नोमि। अच्छा अच्छा, श्रूयतां श्रूयताम्। आनम्। अन्ये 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 सन्दहस्यन्ति किम्? जी स्वामित्रणाः सर्वेषां पार्श्वे मया इङ्कं प्रेषितं स्वामित्रणाः। अच्छा, तो इदानीम् एतावता यदस्माभिः अधीतं तस्य किमपि संक्षेपः पुनरावलोकनं क्रियते, विहङ्गावलोकनम्। आचार्य चरण कमलेभ्यो नमो नमः। नारायण नारायण। तदयुक्तं यदुक्तं रूपप्रत्यायकेन चक्षुषा द्रव्यसिद्धिवत् विधिपरैरपि वेदान्तैः ब्रह्मसिद्धिः तदयुक्तम्। अत्र दृष्टान्ते वैषम्यं प्रतिपाद्य वेदान्तानां विधिपरत्वेन ब्रह्मपरत्वं दुष्यते। किन्तु तत्र तात्पर्यं यत्र तात्पर्यं तत्र प्रमाणम्। चक्षुषा द्रव्यसिद्धिवत् विधिपरैरपि वेदान्तैः ब्रह्मसिद्धिः। ये आवापोदवाप एकस्मिन् ग्रन्थे रामचन्द्रमहाभागा आवापोदवाप इत्यस्यर्थः अन्वयव्यतिरेकः इति कृतम्। एवम् आचार्य, पदानाम् अन्वयो आवापः, व्यतिरेकः उद्वापः। उद्वाप एवम् आचार्य। तो ब्रह्मणः ब्रह्मप्रमापकत्वं ब्रह्मज्ञानं मोक्षोपकारकत्वं मोक्षोपकारकं प्रति विधायकं उक्तं युक्तम् एव। तत्र श्रोतव्यो आत्मा वा रे द्रष्टव्यः श्रोतव्यो मंतव्यः निदिध्यासितव्यः इत्यादि इत्यस्मिन् ब्रह्मण विधिपरत्वमपि युक्तम्। समिदो यजति इत्यादीनां वाक्यानां पंचप्रयाजादि विधायकत्वं तदनुष्ठानक्रम विधायकत्वं चेत् च इति उभयपरत्व दर्शनात्। यद्वेदान् प्रमादकत्वं ब्रह्मज्ञान विधायकत्वं च न संभवति इति यत् वादिना प्रोक्तं विधिपरत्वेन ब्रह्मपरत्वानुपपत्तेः तदत्र तत्र पंचप्रयाजादि वाक्येन तस्य निराकरणं जातं। ब्रह्मप्रमापकत्वं ब्रह्मज्ञानं मोक्षोपकारकं प्रति विधायकत्वं च युक्तमेव ननु ब्रह्मनिवेदवाक्यादेव ज्ञाते तद्ज्ञानविधिरप्रयोजनः तत्प्रयोजनस्य पुरोज्ञानादेव संभवादिति चेत् न एवं।
गर्ग महाभागा संहिता वेदांतानां ब्रह्मवरत्वम् कथं भेद ज्ञान विषये रूपवत्तेः कथं भेद इति चेत् यद शब्दजन्यं न तत् साक्षात्कार हेतुः किन्तु उपासना रूपं ज्ञानमेव यथा श्रूयते ध्यातामुनिर्गच्छति भूतयोनिं समस्तसाक्षिं तमसः परस्ता ज्ञाननिर्वधनादेव पाशं दहति पंडितः इत्यादिषु ज्ञात्वा देवम् उच्यते सर्वपाशैः ईशं तं ज्ञात्वा मृता भवन्ति इत्यादिषु तथा हि श्रोतव्य इति श्रुतिवाक्येभ्यो मन्तव्यश्च उपपत्तिभिः ज्ञात्वा च सततं ध्येय एते दर्शनात् हेतवः इत्यत्र श्रवणमनन संपन्न ज्ञान विज्ञान ज्ञानाविनाभूतं निदिध्यासनम् श्रवण मनन संपन्न ज्ञान अविनाभूतं निदिध्यासनं ब्रह्मणः साक्षात्कारे निमित्तम् इति स्मर्यते अत उपासना रूपं ज्ञानं मोक्षफलम् विधीयते अस्मिन् उपासना समुच्चयवादिनः भवन्ति मे पाशुपत ओम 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 प्रणम्यन्ते स्वामी चरण नारायण ततश्च रात्रिसत्रन्यायेन ज्ञात्वा देवम् उच्यते सर्वपाशे इति अर्थवादावगत मोक्षकामोऽधिकारी कल्पनीयः अच्छा तज्जलानिदिशान्तोपासीत रूप प्रत्यायकेन चक्षुषा द्रव्यसिद्धिः वत् विधिपरैरपि वेदान्ते ब्रह्मसिद्धिः भवति तदयुक्तं ये पूर्वपक्षः आसीत् ननु संविधादिवाक्यानि केवलं प्रयाजानां विधायकानि न तदनुष्ठानक्रमे तात्पर्यवन्ति किन्तु तेषां पाठक्रमेण तदर्थानुष्ठानक्रम इति नैकस्य उभयपरतायाम् इदमुदाहरणम् इति चेत् न यथा समिदादिवाक्यानि परमेश्वरेण आध्येतॄणां तदर्थप्रतीतिर्भवतु इति इच्छया उच्चारितान् तथा पाठक्रमेण तदर्थानुष्ठानक्रमप्रतीतिर्भवतु इति अपि इच्छया क्रमविशेषे तानि उच्चरितानि इति तेषां तत्र तात्पर्य अनिवारणात् पाठक्रमेण तदर्थानुष्ठानक्रम तत्र उभयपरता एतेषां वाक्यानां प्रयाजादिविधायकवाक्यानां समुदायवाक्यानां न सिद्ध्यति इत्यपि इति पक्षः अत्र निराकृतः तत्प्रमितिशेषत्वं तात्पर्यम् इत्यभ्युपगमेऽपि क्रमविशेषेण पठितानां विधिवाक्यानां तत्तदर्थानुष्ठानक्रमप्रति प्रमिति तत्सद्गुरुब्रह्मणे नमः
प्रमितिशेषत्वस्यापि सत्त्वेन तत्र तात्पर्य अनिवारणात् अतएव शिवं पूजयता गंधा लेपनीयाः। अत्र वाक्ये यदि उपचाराणां व्यत्यासेन समर्पणं क्रियते महार्घमञ्जरीकारमते परिमले परिमले तत्र महेश्वरानन्दनाथेन आकाशपुष्पं गन्धवान् पुष्पः इति लिखितम्। तो एषां क्रमे शिवं पूजयता गन्धालेपनीया धूपो दातव्यः पुष्पाणि अवकिरितव्यानि इति वदन्तं प्रति नायं क्रमः। किन्तु गन्धो लेपनीयः तत्र गन्धः जिघ्राप्यते श्रवण घ्राणेन्द्रियस्य पृथ्वी संबंधात् पृथ्वी गुणः गन्धः जिघ्राप्यते। पुष्पाणाम् आकाशगुणत्वात् पुष्पाणि शब्दात्मकानि पुष्पाणि समर्प्यन्ते। गन्धो लेपनीयः पुष्पाणि अवकिरितव्यानि धूपो दातव्यः दीपः दर्शितव्यः नैवेद्यं समर्पितव्यः इति क्रमेण उच्चरितानां विधिवाक्यानां सर्वदानुष्ठानक्रमे तात्पर्यं न स्यात्। तदा तदभिमतक्रमनिषेधपूर्वकं क्रमान्तरोपदेशविषयतया एव प्रत्युक्तिर्न संगच्छते। अत्र केवलं विधिपराणां प्रयाजादि समिदादिवाक्यानां विधिपरत्वे सति अपि अनुष्ठानक्रमे तत्र तात्पर्यं वर्तते, अनुष्ठानक्रमः अपि वर्तते, विधिपरत्वम् अपि वर्तते। किन्तु तेषां पाठक्रमेण अनुष्ठानक्रमः नैकस्य उभयपरतायाम् इति उदाहरणम् एकस्य उभयपरत्वं नाम अनुष्ठानक्रमः और अपरः पाठक्रमः। पाठक्रम अनुष्ठानक्रमयोरपि भेदः वर्तते। तो ऐकपरत्वम् अत्र नास्ति इति शंका निवारिता। न क्रमान्तरोपदेशविषयता एव प्रत्युक्तिर्न संगच्छते ननु विधिवाक्यसन्दर्भे विधेयपदार्था एव शब्दप्रमाणकाः न तु तेषां क्रमः। अत्र प्रसिद्धम् एतत् पाठक्रमात् अर्थक्रमः बलीयान् भवति। यद्यपि पाठक्रमे गन्धः लेपनीयः पुष्पाणि अवगिरितव्यानि धूपो दातव्य इति क्रमः वर्तते, अत्र पाठक्रम एव एतत् पाठक्रमः एव एषः पाठक्रमम् अपेक्ष्य अर्थक्रमः बलीयान् भवति। तदैव तत्र विधिवाक्यसन्दर्भे विधेयपदार्थाः एव शब्दप्रमाणकाः न तु तेषां क्रमः। तस्य अपरार्थत्वात् वाक्यार्थत्वात् च न अपदार्थत्वात् अवाक्यार्थत्वात् च क्रमस्य पदार्थत्वमपि नास्ति और वाक्यार्थत्वमपि नास्ति। किन्तु एकेन कर्त्रा बहुनां पदार्थानां युगपदनुष्ठातुम् अशक्यत्वात् क्रमाकांक्षायां पाठक्रमसन्निधापितः तत्क्रमो गृह्यत इत्येवम् उपस्थितिलाघव सहकृतार्थापत्तिगम्यत इति चेत् न क्रमस्य प्रत्येकविधिवाक्यार्थत्वाभावेऽपि क्रमपठित अनेकवाक्यार्थत्वोपपत्तेः। तो जी भोवी जी जी स्वामी जी ना स्पष्टं भवति न वा? जी स्वामी जी ना किंचित किंचित भवतां पुरतः ग्रन्थः वर्तते? जी स्वामी जी ना अच्छा, या यदि ग्रन्थः पुरतः नास्ति तर्हि अस्य अर्थः सम्यक् न भविष्यति, न लगिष्यति। वर्तते स्वामी जी। अच्छा जी, तो क्रमस्य तत्र क्रमः पाठक्रमः और अनुष्ठानक्रमयोरत्र विवादः चलति। उभयोः यदि अनुष्ठानक्रमः पाठक्रमे न लिखितं न वर्तते तो तर्हि अनुष्ठानक्रम एव तत्र अनुष्ठानक्रमः एव मुख्यम्।
तत्र अनेन शङ्का क्रियते पाठक्रमसन्निधापितः तत्क्रमो गृह्यत इत्येवम् उपस्थिति लाघव सहकृतार्थापत्तिर्गम्यत तत्र उपस्थिति लाघव कृत सह लाघव सहकृत अर्थापत्तिः अत्र भवति इति चेत् न क्रमस्य प्रत्येक विधिवाक्यार्थत्वाभावेपि क्रमपठित अनेकवाक्यार्थत्वोपपत्तिः पाठक्रमेण सन्निधापितः पदार्थक्रमो गृह्यत इति वदतापि जब क्रमेण सन्निधापितः पदार्थक्रमो गृह्यत इति वदतापि पाठक्रमेण सन्निधानस्य क्रमपठितेन क्रमपठित अनेकवाक्यजन्यज्ञानविषयत्वाद् अन्यस्य वक्तुम् अशक्यत्वात् अन्यथा पाठक्रमस्य यदि क्रमपठित अनेकवाक्यजन्यज्ञान विषयत्वात् अन्यस्य वक्तुम् अशक्यत्वात् केवलं सन्निधिमात्रेणैव यदि सन्निहित किं कृतं लाघव सहकृत अर्थापत्ति प्रसङ्गस्स्यात् चेत् सन्निधापितः पदार्थक्रमो गृह्यत इति वदता सन्निधापितः पदार्थक्रमो गृह्यत इति वदतापि पाठक्रमेण सन्निधानस्य क्रमपठित अनेकवाक्यजन्यज्ञानविषयत्वात् अन्यस्य वक्तुम् अशक्यत्वात् अन्यथा पाठक्रमस्य स्वातन्त्र्येण क्रमप्रमितिजनकत्वे तस्य प्रमाणान्तरापत्तेः तस्मिन्नपि पक्षे वाक्यविशेषाणां पाठक्रमस्यैव तदर्थानुष्ठानक्रमप्रमितिजनकत्वेन विशेषणतया तेषामपि तज्जनकत्वावश्यं भावात् च यदि पाठक्रम तत्र क्रमपठित अनेकवाक्यजन्यज्ञानविषयत्वात् नहीं पाठक्रमेण सन्निधापितः पदार्थक्रमः यदि गृह्यते तो पाठक्रमस्य स्वातन्त्र्येण क्रमप्रमितिजन्यत्वे क्रमप्रमितिजनकत्वे तस्य प्रमाणान्तरतापत्तेः तस्मिन्नपि पक्षे वाक्यविशेषाणां पाठक्रमस्यैव तदर्थानुष्ठानक्रमप्रमितिजनकत्वेन विशेषणतया तेषामपि त्यजनकत्वावश्यं भावाच्च तज्जनकत्वात् अनुष्ठानक्रमप्रमितिजनकत्वम् अवश्यं भवितव्यम् अवश्यं भविष्यति तवस्य श्रुतिमूलार्थापत्ति गम्यत्वपक्षेऽपि धूमवन्युभयबोधनाय प्रवृत्तस्य पर्वते धूम इति वाक्यस्य धूमवन्योरिव अनुष्ठेयपदार्थत्वक्रमबोधाय प्रवृत्तानां क्रमपठितविधिवाक्यानां शब्दतन्मूलप्रमाणान्तरगम्ययोः अनुष्ठेयपदार्थजाततत्क्रमयोः तात्पर्यनिवारणश्चेति भावः एवं वेदान्तानां ब्रह्मणि विधौ च तात्पर्य संभावनायाम् एकदेशीयुक्तं दृष्टान्तं निरस्य एकदेशीयुक्तं दृष्टान्तं चाक्षुषाम् यथा रूपप्रत्यायकेन चक्षुषा द्रव्यसिद्धिवत् विधिपरे यथा रूपप्रत्यायकेन चक्षुषा द्रव्यसिद्धिर्भवति एवमेव एकेन वेदान्तवाक्येन विधित्वं विधिपरत्वं और ब्रह्मपरत्वम् अपि सिद्ध्यते अत्र वेदान्तानां ब्रह्मणि विधौ च तात्पर्यसंभावनायाम् एकदेशीयुक्तं दृष्टान्तं निरस्य स्वाभिमतो दृष्टान्तः समर्थितः स्वाभिमतः शब्दस्य तात्पर्यवन्तः तात्पर्यवान् शब्दः अत्र प्रमाणं न तु चाक्षुषं न दृष्टान्तः दृष्टान्ते एकदेशीयुक्तं दृष्टान्तं निरस्य अथ तेषां वेदान्तकरणकज्ञानविधौ तात्पर्यं इति तन्मतं निरस्य तन्मूलक उपासनाविधौ तात्पर्यम् इति स्वमतं समर्थयितुं तन्मते अनुपत्तिम् आशङ्कते ननु इति यदि वेदान्तकरणकं शब्दं ब्रह्मज्ञानं मोक्षजनकं तदा तेभ्यः स्वतः प्राप्तस्यैव तस्य मोक्षजनकत्वोपपत्तेः व्यर्थं तत्र विधिकल्पनम् ननु ब्रह्मणि वेदान्तवाक्यादेव जाते तज्ज्ञानविधि अप्रयोजनः
ब्रह्मणि वेदान्तवाक्यादेव यदि ब्रह्मज्ञानं भवति तो तस्य विधिः तत्र न भवति। विधेः सप्रयोजनत्वं निरस्यते। यदि वेदान्तकारणकं शाब्दं किं ब्रह्मज्ञानं मोक्षजनकं तदा तेभ्यः स्वतः प्राप्तस्यैव तस्य मोक्षजनकत्वोपपत्तिः व्यर्थं तत्र विधिकल्पनं। तत्र विधिकल्पनायाः आवश्यकता एव नास्ति। वेदान्तवाक्येभ्यः शांत तज्जलान् इति शांत उपासीत इत्यादिवत् अस्मिन् उपासीत यत्र विधि तत्र आभासमात्रं वर्तते। तो अत्र उपासनापराणां ब्रह्मदृष्टिरुत्कर्षात्। तो तत्र ब्रह्मदृष्टिः उत्कर्षात् इत्यनेनैव ब्रह्मदृष्टिः प्राप्यते। आदित्यादौ उद्गीत इति प्रसंगे आदित्यादौ ब्रह्मदृष्टिः आत्मदृष्टिम् अपेक्ष्य ब्रह्मदृष्टिरेव उत्कृष्टा, अतएव ब्रह्मदृष्टिः उदेया। तो अनेन वाक्येनैव ब्रह्मदृष्टिः जायते। यश्चासौ आदित्ये पुरुषः यश्चासौ पुरुषः सोऽहमस्मि यश्चासौ आदित्ये पुरुषः स एक यश्चास्मिन् पुरुषे। तो अत्र अभेदपर वाक्येभ्यः ब्रह्मज्ञानं जायते एव। तो तत्र विधि आदित्ये तत्र उपासना विधि स्वतः प्राप्त्येव मोक्षजनकत्व तत्र न उपपन्नम्। मोक्षजनकत्वं तत्र विधिपरत्वं तत्र विधिकल्पनं व्यर्थम्। विधिकल्पनं तत्र व्यर्थं भवति। ये राम सलीम आवागस प्रणन्ति स्वामपद नमो नारायण। नारायण। व्यर्थं तत्र विधिकल्पनं न हि स्वतो असमर्थं विधि संस्पर्शेन सामर्थ्यं लभ्यते। यदि स्वतः असमर्थं नाम वेदांतानां यदि केवलं ब्रह्मपरत्वम् एव विधिपरत्वं नास्ति तो ब्रह्मपरत्वे यदि कदाचित् दौर्बल्यं स्यात् तो ब्रह्मपरत्वं विधिपरत्वस्य उपोद्बलकत्वेन ब्रह्मपरत्वं ब्रह्म मोक्षजनने सामर्थ्यं न जायते। यदि क्वचित् फलं भवति क्वचित् फलतया काचित्सु श्रुतिषु एवं वरं भवति अपि तत्र केवलं तत्र आभासमात्रं प्रतीयते। न च विहितं समादिकम् इति कर्तव्यता योगात् मोक्षजनने समर्थं भवेदिति नान्यत् इति वाच्यम्। मोक्षजनने समर्थं भवेत् नान्यत् इति वाच्यम्। तत्र विधिजनकत्वे विधिजनक समाधि शांतो दान्त उपरता तितिक्षु श्रद्धावित्तो भूत्वा आत्मन्येव आत्मानम् अनुपश्येत। क्वचित् पाठभेदः अपि वर्तते। शांतो दान्ता उपरतः तितिक्षुः विद्वान् श्रद्धावित्तो भूत्वा आत्मन्येव आत्मानम् अनुपश्येत। अत्र विधिः वर्तते न। तो यदि विधिः वर्तते पश्येत इति विधिः वर्तते तो न स्वतो असमर्थं विधि संस्पर्शेन सामर्थ्यं लभ्यते। तो तत्र आत्मन्येव आत्मानम् अनुपश्येत। कः पश्येत? एकः पुरुषः। किमर्थं पश्येत? द्वितीयः पक्षः। तो आत्मानम् अनुपश्येत तत्र मुमुक्षुः अनुपश्येत। द्वितीयः शांतोदान्त उपरता तितिक्षुर्विद्वान्। शांतोदान्त इति शमदम उपरति तितिक्षु श्रद्धा समाधान मोक्षोत्व पर्यन्तानाम् अनेन अस्मिन् समावेशः जायते। समादिकं हि ज्ञानांगभावं भजत चित्तैकाग्र संपादन द्वारा ज्ञानस्वरूप निष्पादकतया सन्निपत्य उपकारकतां भजेत। समाधीनाम् इति कर्तव्यता एवं समाधि युक्त एव आत्मन्येव आत्मानम् अनुपश्येत्। तत्र विधिः अपि वर्तते ब्रह्मपरत्वम् अपि वर्तते। उभयोः विधिपरत्वं ब्रह्मपरत्वं च वेदान्तेभ्यः वेदान्तवाक्येभ्यः प्राप्यते। तो तच्चेत् ज्ञानं समादिकं विना अपि उत्पद्यते। किं तदभावेन तस्य वैकल्यमापद्यते। तो अत्र एकः पक्षः यदि केवलं
वेदान्तानां ब्रह्मपरत्वपक्षे यदि विधिः नास्ति, समाधिविधिः नास्ति, तो तत्र समाधिविहीनस्य अपि वेदान्तं तत्र ज्ञानं जन्यते। शब्दज्ञानमूलकं यद् ज्ञानम् अत्यन्तचित्तैकाग्र्यसम्पादनसाध्यं तच्चेत् ज्ञानं समाधिकं विना अपि उपपद्यते। किं तदभावेन तस्य वैकल्यं, ज्ञानस्य किं वैकल्यम्? अत्र एकः पञ्चदशीकारमते तु रामचन्द्रमहाभागा यदि विक्षिप्तचित्तः अनवहितः तर्हि स तु ब्रह्मज्ञः, यदि समाहितचित्तः स ब्रह्म एव स्वयं, ब्रह्म एव शिव स्वयं। सत्यमाचार्य एवमेव अस्ति। अत्र समाधि तु तत् मन्ये सकृद् उत्पन्न ज्ञानपक्षे एवं भवति। यस्य ज्ञानम् उत्पन्नं स यदि विक्षिप्तः अपि वर्तते तर्हि अपि तस्य ब्रह्मज्ञानित्वे ब्रह्मज्ञानित्वं तस्य न वाच्यते। न स पुनरावर्तते इत्यादि श्रुतेः आचार्य। पुनरावृत्तिः तत्र तादृशरूपेण परिणमनं न भवति, यतो सता सिद्धत्वात् ज्ञातं तस्य तावदेव चिरं यावन्न विमोक्ष्य अथ सम्पत्स्ये। तर्हि सम्पत्त्यनन्तरं केवलं विक्षेपरूप आवरणम् एव प्रतिभासरूपेण भासमानं, वस्तुतः तत् अन्यरूपेण तत्र परिणामं न भवितुमर्हति। एवं तत्र विधिपरत्वाभावेपि शान्तो दान्तो प्रतिदिक्षु श्रद्धावित्तो भूतो आत्मन्यात्मानं अनुपश्येत। तत्र विधिः यत् विधेरभावेपि समाधिकं तत्र किं वर्तते, भूतं हि ब्रह्म। तत्र पुरुषव्यापारतन्त्राभावात् न हि एकाग्रचित्तस्य किमपि ब्रह्मज्ञानम् अधिकं जायते, विक्षिप्तचित्तस्य न्यूनं जायते। सत्यमाचार्य, भूतत्वादेव। तो अत्र साधु अनेन आशङ्कितं यत् तत्र किं तस्य किं वैकल्यं, तदभावेन तस्य किं तदभावेन तस्य वैकल्यम् आपद्यते ब्रह्मणि। तत्र स्वप्रकाशात्मकत्वपक्षे स्वसंवेद्यत्वपक्षे अपि ब्रह्मणा यतो हि अन्तःकरणसम्भिन्नं बोधः अत्र अपेक्षते। तत्र चित्तैकाग्र्यं सम्पाद्य अन्तःकरणातीतत्वमात्मनः जानाति, यदवा एकाग्रेण चेतसा आत्मानं जानाति एवं जानाति। तत्र विक्षिप्तेन चेतसापि यदि ज्ञानं जायते तो समाधिविधीनाम् अभावे, समाधीनाम् अभावे ज्ञानस्य किं वैकल्यम् आपद्यते। तस्मात् शब्दज्ञानमूलकं यद् ज्ञानम् अत्यन्तचित्तैकाग्र्य सम्पादनयत्न साध्यं तदेव ज्ञानं मोक्षार्थं विधेयम् इत्यभ्युपगन्तव्यं, न तु शाब्दज्ञानम् इति भावः। तत्र केवलं शाब्द अक्षरग्रहण पदार्थग्रहण मात्रम् एव, तत् अक्षरग्रहण पदार्थग्रहण मानवहितचित्तानाम् अपि ये बालक मानवकादीनां बहु दृश्यते। अत्र केवलं शाब्दज्ञानं नाभिप्रेतं, किन्तु तदेव ज्ञानं मोक्षाय। यद् ज्ञानम् अत्यन्तचित्तैकाग्रसम्पादन यत्नसाध्यं तदेव ज्ञानं मोक्षार्थं विधेयम् अभ्युपगन्तव्यं, न तु शाब्दज्ञानम् इति भावः। स्वयं तथा भूतज्ञानानन्तरं विधेयं प्रदर्शयन् समाधत्ते वाक्येन इति। किं तत् शाब्दज्ञानाद् विलक्षणं ज्ञानं यत् साक्षात्कारं जनयितुं शक्नुयात् इति पृच्छति, कथम् इति। कथं भेद इति चेत् यद् शब्दजन्यं न तत् साक्षात्कार हेतुः, किन्तु उपासनारूपं ज्ञानमेव। तथा च श्रूयते ध्यात्वा अनुनिगच्छति भूतयोनिम्। आदौ अपि श्वेताश्वतरोपनिषदे प्रथमे मन्त्रे तेभ्यः प्रोक्तं ते ध्यानयोगानुगता न पश्यन्। आदौ किं कारणं ब्रह्म कुतोस्म जाता जीवामकेन क्वच सम्प्रतिष्ठा, तत् शाब्दं ज्ञानेन, शाब्देन ज्ञानेन तेषां समाधानं नाभूत् ब्रह्मवादिनाम्। अतएव ते ध्यानयोगानुगतान् अनुपश्यन्। आत्मन्येवात्मानं स्वात्माभेदेन अभ्युपगतः
तैः स्वात्माभेदेन ब्रह्म ब्रह्मतत्त्वं तैः अभ्युपगतम् तो इत्येव शैवागमिकानां तत्र गुणकारिकायाम् और अनुभवसूत्रेषु मोक्षकारिकायामपि श्रवणमनननिधिध्यासन तदनन्तरं भवति साक्षात्कारः अयमेव क्रमः भामती प्रस्थानेपि एवमेव जनैः स्वीक्रियते मुख्यतस्तु श्रवणादेव मोक्षः श्रवणे प्रतिबन्धानां चित्तविक्षेप और मलावरणादीनाम् अपाकरणाय श्रवणमनननिधिध्यासनादीनाम् आवश्यकता वर्तते और आपाततः ज्ञानं तु श्रवणेनैव भवति अविद्यायाः निवृत्तिः श्रवणेनैव भवति श्रवणे शास्त्रीयेणैव महावाक्येन समूलस्य तस्य अज्ञानस्य निवृत्तेः व्यूपाहवनीयादिवत् किं तत् शाब्दज्ञानाद् विलक्षणं ज्ञानं यत् साक्षात्कारं जनयितुं शक्नुयात् इति पृच्छति कथम् इति ध्यानोपासनादि शब्दवाच्यं निरन्तरस्मृतिसन्तानरूपं ज्ञानं तदित्याह किं तद्ज्ञानं शब्दवाच्य शब्दज्ञानात् विलक्षण श्रीवैष्णवानां मतेऽपि एके विशिष्टाद्वैतिषु प्रतिवादभयङ्कर अण्णरङ्गाचार्य महाभागाः आसन् अणङ्गराचार्य भवता कदाचित् दर्शनं कृतं न वा प्रतिवादभयङ्कर तेषाम् उपाहुः विरुदः आसीत् येषां लेखे अहं क्वचित् तेषां लेखेषु क्वचित् लिखितं तत्त्वमस्यादि महावाक्यानां चित्तैकाग्रता सम्पादनाय उपासनायां समूर्वगत्वेन एव उपादेयता वर्तते पादसमानाधिकरणे भागत्यागित्यादिरीत्या अभेदज्ञाने प्रयोजनं नास्ति एव तो यदि तत्र प्रयोजनं नास्ति अभेदज्ञाने तत्र केवलम् अभेदज्ञाने अस्य प्रयोजनम् इति शाङ्करं मतं एभ्यः शाङ्करं मतं निराचिकीर्षया एवं परिकल्प्यते विशिष्टाद्वैते तु महावाक्यं नाम न भवति किमपि भवति वा तत्र उपासनैव तत्र तस्यत्वमसि भेदभावनैव तत्र तस्यत्वमसि इत्यादि सम्बन्धबोधपूर्वकमेव तत्र समर्पक भावः शेषी भावः कल्प्यते आचार्य एतो अर्पणनिगतात् तथा हि दर्शनम् छन्दो विधानान्येति चेत् न चेतो अर्पणनिगतात् तथा हि दर्शनं ब्रह्मसूत्रं वर्तते तत् अत्रेभ्यः केवलं शाङ्करमते भागत्यागलक्षणया महावाक्यस्य अभेदे तात्पर्यं निश्चीयते इति कृत्वा एभ्यः तद्विखण्डनाय तस्य खण्डनाय एवं चित्तैकाग्रता उपासनायां समर्वकत्वम् इत्यादि प्रपञ्चितम् एवं पूर्वाग्रहः अस्ति आचार्य नो चेत् तत्र महावाक्यम् एभ्यः नैव स्वीकृतः यापि वर्तते तस्य शास्त्रार्थः पुरा जातः ऐतदात्म्यमिदगुं सर्वं सात्मा इत्यादि सम्पूर्णं वाक्यम् एव तत्र वर्तते नैवाक्यांशः महावाक्यत्वेन स्वीक्रियते एभ्यः इत्यादिषु न किन्तु अनेनापि समर्थितं श्रीकण्ठाचार्येण और किं नामधेय ये उपासना समुच्चयवादे महावाक्यादीनां वेदान्तवाक्यानां चित्तैकाग्रता अविच्छिन्न तैलधारा प्रवाहवत् चित्तस्य भगवती समर्पणे प्रयोजनं वर्तते तर्हि एव समासेभ्यः समासान्तरं परिकल्प्य महावाक्यार्थस्य बहुविधः तर्हि एव ये द्वैताः द्विविधा वीताः एवं नानात्ववादिनः बहुधा वीता इत्यादिषु इत्यनेन ध्यानोपासनादि पदघटितानि फलयुक्तत्वानि गृह्यन्ते एवं फलयुक्तवाक्येषु श्रुतानां ज्ञानसामान्यवाचिपदानां छागपशुन्यायेन उपासनारूपज्ञाने पर्यवसानम् इत्यभिप्रेत्य
तथा भूतानि वाक्यानि पृथक् उदाहरति ज्ञात्वा इति ज्ञात्वादेवं मुच्यते सर्वपाशैः तत्वेभ्य इति ध्यात्वादेवं गच्छति मुनिर्गच्छति भूतयोनिं ज्ञाननिबधनादेव पाशं दहति पंडिताः और देवं ज्ञात्वा देवं मुच्यते सर्वपाशे ये ज्ञात्वा यत्र ज्ञात्वा देवं मुच्यते सर्वपाशे ज्ञानमंत्रेण नहीं ज्ञानमंतरेण पाशानां मोक्षः और अतएव मोक्ष एव तावत् न सिद्ध्यति यदा चर्मवदाकाशं वेष्टयिष्यन्ति मानवाः तदा देवमविज्ञाय दुःखस्य अन्तो भविष्यति दुःखस्य आत्यन्तिकी निवृत्तिः एव परमानंद प्राप्तिः तत् केवलं ज्ञानेनैव भवति इति प्रकारान्तरेण इभ्यः अपि स्वीकृतम् उपासनारूपम् एव ज्ञानं वेदान्तेषु फलाय विधेयम् इत्युपासनावाची पदविशेष पठित वाक्योदाहरणेन दर्शयति तथा च श्रूयते छान्दोग्योपनिषदि आदौ एव तत् लिखितम् उपासनया ब्रह्मलोक देवलोक प्रतिपत्तिकरः उपासनया मोक्षः न भवति क्रममोक्षः नाम तत्र क्रममुक्तिः अतीव दुर्बलपक्षे तत्र मोक्षाभास एव भवति एवं च फलयुक्तवाक्येन श्रुतानां ज्ञानसामान्यवाचिपदानां छागपशुन्यायेन जातं ननु उदाहत्रशङ्का भवति ननु उदाहरितेषु वाक्येषु विधेयज्ञानस्य मोक्षजनकत्वमेव प्रतीयते न तु मोक्षजनक साक्षात्कारजनकत्वम् इत्याशङ्क्य उदाहरितश्रुतीनाम् उपब्रह्मणानुसारेण साक्षात्कारद्वारा मोक्षजनकत्वे तात्पर्यं न तु साक्षादिति दर्शयितुम् उपब्रह्मणम् उदाहरति तथा हि उपब्रह्मणम् इतिहास पुराणाभ्यां वेदार्थम् उपब्रह्मयेत् इत्येव उपब्रह्मणम् अन्यत् किमपि वा आचार्याणामेव प्रामाण्यमाचार्यत्वे तेभ्यः अप्पय्य दीक्षितेन उपब्रह्मणम् अपि प्रमाणीकृतम् यदि शब्दप्रमाणं तर्हि शब्दमेव प्रमाणं स्यात् उपब्रह्मणं तु तत्र तस्य शब्दानाम् अर्थावगति सौकर्याय एव भवति उपब्रह्मणम् सत्यं वेदार्थस्य स्पष्टताया एव मोक्षजनकत्वे तात्पर्यं न तु साक्षादिति दर्शयितुम् उपब्रह्मणम् उदाहरति तथा हीति श्रवणेन जातम् उपपत्ति अनुचिन्तन रूपेण मननेन स्थिरीकृतं च ज्ञानं श्रवणमननेन संपन्न ज्ञानं तेन कारणभूतेन अविनाभूतं निदिध्यासनं ज्ञानं स्वार्थे सन् प्रत्यय ये को वर्तते निध्यासने निदिध्यासनं सन्नन्तं वर्तते संपदा असधातु लुट् आसनमिति स्वभाव आनि ल्युट् प्रत्यय कृते सति आसनातन नि यति ध्यासनं नि शेषेण नि पूर्वक धातु निदिध्यासनं हाँ जी इत्तुम स्वर्गीय घो की घोषण्य धातु स्वर्गीय पूर्व पदे घिक्की प्रत्यास है निधि निधि तस्मात् आसन निध्यासनम् निदिध्यासनम् अत्र स्वार्थे सन् प्रत्यय इति लिखितं स्वार्थे सन् प्रत्यय अत इति मोक्षजनक साक्षात्कार साधनत्वादेव उपासनारूपं ज्ञानं मोक्षफलं विधीयते एका वेदांत प्रक्रिया वर्तते तदतीव मंदाधिकारिणां प्रति तस्य नाम अवच्छेदवाद प्रक्रिया अवच्छेदवाद प्रक्रियायां तत्त्वमस्यादि महावाक्यानां साक्षात्कारः समाधौ भवति
न तु साक्षात् मोक्षसाधनत्वात् पूर्वं फलयुक्तानि उपासनावाक्यानि उदाहृतानि इदानीं गुणयुक्तवाक्यानि उदाहरति आत्मनि इति। शरीरे हृदयाकाशमध्ये इत्यर्थः। तद्विवरणार्थं द्वितीय उदाहरणं शांत उपासीत इति समगुणयुक्तोपासनाविधिः इति उपास्व इति प्राचीनयोग्योपास्व। व्याहृति शरीरकत्वादि गुणयुक्तोपासना विधिः। ये आदित्यमंडले व्याहृति अवयव पुरुषः इति अधिकं वर्तते। ये तत्र ये आदित्यमंडलांतरवर्ती आदित्यमंडलांतर्गत पुरुषस्य व्याहृत्यवयवत्वं तस्य भूशिरः भुवः बाहु स्वः पादौ इत्यादि रीत्या उपासना क्रियते। किन्तु तस्यैव हृदयाकाशे यस्मिन् पुरुषे यश्चासावादित्ये स एकः इति तित्तिर्याणां पाठम् अनुसृत्य शरीरे हृदयाकाशमध्ये इत्यर्थः। तद्विवरणार्थं द्वितीय उदाहरणं शान्त उपासीत। समगुणयुक्तोपासना विधि इति प्राचीनयोग्योपास्व इति व्याहृतशरीरकत्वादि गुणयुक्तोपासना विधि। तत्र प्राचीनयोग्य इति शिष्यते। प्राचीनयोग्योपास्व ये भूरिति वा अयं लोकः भुव इत्यन्तरिक्षं स्व इति वा असौ लोकः इत्यादि व्याहृत्यवयवपुरुषः तस्य व्याहृतिशरीरकत्वादि गुणयुक्त उपासना विधि। तत्र प्राचीनयोग्य इति शिष्यसम्बोधनम् इति शब्दः। तो प्राचीनयोग्योपास्व प्रागुक्त प्रकार परामर्शी चकार पूर्वोदाहृतऋषिर्भिः समुच्चयात् ब्रह्मस्वरूपं प्राचीनयोग्योपास्व इत्यादिषु च तथा ब्रह्मविदाप्नोति परम् इत्यादिषु ब्रह्मस्वरूपोपासना तद्फलादिकम् उपदिश्यते। ये हृदयाकाशे त्रिउपनिषद पाठः वर्तते। यो वेद निहितं गुहायां यो वेद निहितं गुहायां सः ब्रह्मण आनंदं ब्रह्मणो विद्वान् न बिभेति कुतश्चन। एवं तत्र व्याहृत्यवयवः प्रायशः सूर्यमण्डले वर्तते। आकाशे तत्र उभयो ऐक्यम् एव तावत् उपनिषत् तैत्तिरीयोपनिषत् इत्यस्मिन् शैवागमिकेषु एकः तत्र अतीव शाम्भोपायपरः दृष्टान्त उदाहरणं दीयते। सकृज्ञाते स्वर्णे वा किं भावनाकरणादिभिः। यदि कश्चित् पित्तल शकलम् आदाय सुवर्णशकलम् आदाय तस्मिन् पित्तलत्वभ्रमः जायते तो तस्य अवमं पार्श्वे पित्तलं वर्तते सुवर्णं नास्ति अहं विपन्नः। किन्तु सकृत् आप्तपुरुषाणाम् आप्तेभ्यः यदि तस्य पित्तलं सुवर्णे यत् पित्तलत्वभ्रमः आसीत् सभ्रमः यदानीम् उपगतः तदानीं तस्य भावनादिभ्यः इदं सुवर्णम् इति एकाग्रेण चित्तेन आम्रेणनेन तत् पित्तलं सुवर्णं न भवति और सुवर्णं पित्तलं न भवति। यदि न आम्रेड्यते तर्हि सुवर्णं न भवति। सत्यमाचार्य आवश्यकता एव नास्ति आम्रेणस्य। तो एवं चित्तैकाग्रता यावत् मम वाक्यार्थावगतिः तावदेव चित्तैकाग्रता फलितार्थः। पश्चात् प्रारब्धवशात् यदि चित्तैकाग्रता विक्षेपः अपि भवति तो तर्हि तेनैव ज्ञानं न ज्ञेति वा। नैव आचार्य तत्र स्वयं प्रकाशमानस्य आत्मरूपेण दृष्टत्वे पुनः तिरोधानं कदापि न सम्भवति। न भवति। तस्य तु उपस्थितिरेव स्यात् यथा कथञ्चित्। तो येषां मतेपि साक्षात्कारात् पूर्वम् एव मन्ये ज्ञानोपासना समुच्चयः
स्वीक्रियते प्रतिपाद्यते। तथा ब्रह्मविदाप्नोति परम इत्यादिषु ब्रह्मस्वरूपोपासना तत्फलादिकम् उपदिश्यते। अन्यथा सत्यत्वादि विशिष्ट लक्षण सह कथं सकल कामावाप्तिः फलं तादृश फल साक्षात्करणं च सिद्ध्यति। अन्यथा सत्यत्व तत्र उपासनाश्रितो धर्मः जाते ब्रह्मणि वर्तते प्रागुदुपत्तेरजं सर्वं तेनासौ कृपणस्मृतः इति अस्मिन् कारिकायां जाते ब्रह्मणि यत्र केवलं कार्यब्रह्मणः एव कार्यब्रह्मपर्यन्तम् एव उपास्य ब्रह्म भवति। सत्यमाचार्य सत्यम्। ये अत्र बहु अस्य मते तु उपास्य ब्रह्म एव जिज्ञास्य ब्रह्म एव ब्रह्म प्रत्यगात्मा। तत्र भेद एव नास्ति, सततं तत्र शबलत्वेन विगृह्यमाणत्वात्। अशबलं किमपि अस्ति इत्यत्र का आवश्यकता एव नास्ति, सबलस्यैव तत्त्वेन गृह्यमाणत्वात् उपासना विषयत्वमपि स्यादेव। तदेव ब्रह्म त्वं विद्धि नेदं यदि नोपासते इत्यादि वाक्यानि मन्ये यत्र न सत्क्रियन्ते न तु श्रीकण्ठाचार्येण न तु अपय्यदीक्षिते। तत्र यावत् न ज्ञातं तावत् तु तत्र जडत्वेन भासमानं तत् अब्रह्म एव, किन्तु ज्ञाते सति सबलस्यापि तद्रूपेण गृहीतत्वात् शिवशक्त्योः भेदाभावात् अभेदेनैव गृहीतत्वात् सर्वं खल्विदं ब्रह्म इत्यत्र सर्वत्र उपासना कर्तुं शक्यते। न विद्वत्तत्त्वं वयं हेतु यत्त्वं न भवसि। पृथक् तत्त्वं त्वत्तो भगवति न वीक्षामः इति। सत्यमाचार्य सत्यम्। तो सत्यज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोष्णुते सर्वान् कामान् सः ब्रह्मणा विपश्चिता तस्य प्रथमपादेन ब्रह्मरूपत्वम् उक्तम्। सत्यज्ञानमनन्तं ब्रह्म इति सत्यज्ञानमनन्तं ब्रह्म तत्र अस्माकं पक्षे तु असद्व्यावर्तनाय और जड़त्वं व्यावर्तनाय और किं परिचिन्नत्वं व्यावर्तनाय भवति सदादिपदानां निर्देशः। वस्य मते एतेषां मते सदादिविशिष्टः ब्रह्म प्रथमपादेन ब्रह्मस्वरूपम् उक्तं स्वरूपलक्षणाय। द्वितीयपादेन उपासना प्रकारः यो वेदनीयकं गुहायां परमे व्योमन् इति अत्र अधिकरणं स्यात्, किन्तु मन्ये ये अधिकार असत्र परमे व्योमन् अत्र विभक्तिव्यत्ययः अपि शक्यते। सप्तम्या लुक् तुपान्तलुक् सप्तम्या लुक् इति उदाहरणं दीयते। परमे व्योम इति तात्पर्यम्। परमे व्योमन् सोष्णुते सर्वान् कामान् स ब्रह्मणा विपश्चिता। द्वितीयपादेन उपासना प्रकारः, तृतीयपादेन निर्दिशयानंद ब्रह्मरूपं फलम् उक्तम्। एकस्मिन्नेव वाक्ये मानुषादि हिरण्यगर्भान्तेषु यावन्तो भोगाः तेषां सर्वेषां सहत्वे यावदानन्दस्तावत् निर्दिशे ब्रह्मानन्दो हि तेन लक्षणया प्रकाश्यते। स ब्रह्मणा विपश्चिता सोष्णुते सर्वान् कामान्। श्रोत्रियस्य च कामः तस्य यत् प्रोक्तम् एकैकस्य आनन्दस्य मानुष्यम् आनन्दम् आरभ्य प्रजापतेः आनन्दपर्यन्तानां यत् श्रोत्रियस्य च कामः तस्य यत् प्रोक्तं तत् एनमेव आनन्दम् अपेक्ष्य उक्तं वर्तते। चतुर्थपादेन ब्रह्मविद्यायाः तत्साम्यप्राप्तिरुच्यते। सः ब्रह्मणा विपश्चिते। आनन्दं ब्रह्मणो विद्वान् न विभेति कुतश्चन। तत्र ब्रह्मणा साहित्यनेन ब्रह्म यावन्तं स्वात्मानन्दम् अनुभवति तावन्तं तदीयमानन्दं मुक्तोऽप्यनुभवति इति मुक्तस्य ब्रह्मणा परमसाम्यं प्रकाशते। तत्र येषां मतेपि तत्र केवलं
मुक्तः इति मुमुक्षुः स्यात्। मुक्तस्य ब्रह्मणः परमसाम्यं प्रकाश्यते। यत्र साम्यम और ऐक्यम इत्यनयोर्बहुभेदः वर्तते। साम्ये तु सद्वितीयत्वाग्रहः वर्तते। चैत्रस्य मैत्रेण साम्यम, यदि चैत्रे एव मैत्र व्यावर्तनपूर्वकं यदि मैत्रः, तर्हि तत्तु भिन्न एव प्रसङ्गः। तत्र ब्रह्मणा सह इत्यनेन ब्रह्म यावन्तं स्वात्मानन्दम् अनुभवति तावन्तं तदीयमानन्दं मुक्तोऽपि अनुभवति इति मुक्तस्य। अत्र मुक्त इति उक्ते सति जीवन्मुक्त एव मन्ये अत्र अभिप्रेतं। वेदान्तिषु यथा अद्वैतिषु यथा जीवन्मुक्तः जीवन्मुक्तः परिकल्प्यते, तद्वत् यः अपि मुक्त एव। ईश्वर प्रतिविज्ञायाम् और शिवसूत्रादौ अपि मुक्तः तत्र द्विप्रकारः भवति। एकस्तु शिवतुल्यः जायते, शिवतुल्यः जीवन्मुक्तः जायते। यावत् जीवति तावत् शिवतुल्यः, और देहात्ये स तु शिव एव। एवं यहापि मन्ये अभिप्रेतम्। नो चेत् पौर्वापर्यविरोधः प्रसज्यते। ननु वेदान्तेषु उपासनाविधयः तत्र तत्र प्रतीयन्तां नाम तथापि तेषां तात्पर्यलिङ्गसद्भावात् ब्रह्मण्येव प्रामाण्यं नोपासनाविधि उपासना विधिषु इति आशङ्क्य तेषु अपि तात्पर्यलिङ्गसद्भावं दर्शयति। तात्पर्यसद्भावलिङ्गं प्रदर्शयति। तात्पर्यलिङ्गम् उपासनाविधिषु अपि अस्ति इति भावः। अन्यथा अन्यथा कुतस्मात् प्राप्तम्? अन्यथा सत्यत्वादि विशिष्ट ब्रह्मणा सह कथं सकलकामावाप्तिः फलं तादृश ब्रह्म साक्षात्कारकरणं च शक्यति। सदादि विशिष्ट ब्रह्मणा सह सकलकामावाप्तिः अन्यथा कथमपि न सिद्ध्यति। तत्र श्रुतिव्याको उपप्रसङ्गः अपि समयतः ब्रह्मणा विपश्चितः। एवं विद्वान् ब्रह्मणा सह सदादि विशिष्टेन सदादि सद किमासीत् सकल अन्यथा सत्यत्वादि विशिष्ट ब्रह्मणा सह कथं सकलकामावाप्तिः। तदभावे यदि उपासना विधीयेरन् तदोक्तफलावाप्तिः तदुपयोगी ब्रह्म साक्षात्कार उदयश्च न स्यात्। तदभावे सर्वैर्वेदान्तैः महातात्पर्येण ब्रह्मणः प्रतिपादनम् इति विफलं स्यात्। तदुपासना एव तावत् उपासनायामेव सर्वं पर्यवसीयेत। प्राप्त्युपायोपदेशेनैव तत्प्राप्त्युपायोपदेशेनैव तत्साफल्यस्य उपपादनीयत्वात् तस्मात् स्वाध्याय विध्यापादितं ब्रह्मपरवाक्यानां पुरुषार्थपर्यवसायित्वं तत्प्राप्त्युपायविधानं विना न सम्भवति इति उपपत्तिरूपं तात्पर्यलिङ्गम् उपासनाविधिषु अपि अस्ति इति भावः। एवं च वेदान्तानां ब्रह्मणि विधौ च तात्पर्यसत्त्वाद् उभयत्रापि प्रामाण्यं सिद्धम् इति उपसंग ब्रह्मपरवाक्यानि उपासनापरवाक्यानि च विविच्य उदाहरति। तस्मात् सत्यं ज्ञानम् अनन्तम्। उदाहरतेषु ब्रह्मपरवाक्येषु कैश्चित्पदैः सिद्धं रूपं संगृह्णाति सत्यं ज्ञान इत्यादिना इदं पदान्तरोपात्
धर्मविशेषणानाम् अपि उपलक्षणम्। उपक्रमादीनि तात्पर्यलिङ्गानि येषां तथा बहुतैः वेदान्तैर्वेदान्तवाक्यैः निरूप्यते उक्तरूपं ब्रह्म प्रतिपाद्यत इत्यर्थः। ज्ञानाविनाभूतम् ज्ञानाविनाभूतम् ज्ञानाविनाभूतं तदुपासनं च विधीयते। तत्र प्राचीनयोग्योपास्व इत्यत्र ज्ञान अविनाभूतम् उपासना च विधीयते। उपासना विधौ यावदुक्त विशेषण विशिष्टा मम मते रामसलाई महाभाग यदानीम् अस्माकं ये भविष्यति गोष्ठी भविष्यति विदद्गोष्ठी अस्माकं संस्थायाः तत्र कश्चित् विद्वान् एनं पक्षम् आदाय कश्चित् लेखः कुर्यात्। लेखनस्य कश्चित् निबन्धं तत्र अस्य निबन्धनं कुर्यात्। श्रीकण्ठाचार्यमते अप्पय्यदीक्षितमते च उपास्य जिज्ञास्य ब्रह्मणः उपास्य जिज्ञास्य परब्रह्मणः विवेचनम्। उपास्य ब्रह्मणः जिज्ञास्य ब्रह्मणस्य विवेचनम् इति मया क्वचित् लिखित्वा दत्तम् आसीत्। उपासनाविधौ यावदुक्त विशिष्टम् अधिकारिणं दर्शयति अत इत्यादिना। अतो निष्काम निजधर्मोऽपि तु निषिद्धकाम्यधर्मरहितो यथा श्रुतिस्मृतिचोदितकर्मानुष्ठान संपन्न चित्तशुद्धि समाजनुग्रहीत परमशिव भक्ति भावित एव मुमुक्षुः हृदिसारेभ्यः शिवाविधेयं परब्रह्म विदित्वा तदुपासीत इति ज्ञानोपासना विधिः उपपन्नः। तो अस्य ये किं भवति पिण्डार्थः अत्र दीयते। अतो निष्काम निजधर्मोपेतः निष्कामः स्वर्गादिकामनया रहितः निजधर्मोपेता अंतःकरणशुद्ध्यर्थं एव येन धर्मानुष्ठानादिकं विहितं निषिद्ध काम्यकर्मरहितः यथा श्रुतिस्मृति योदित कर्मानुष्ठान संपन्न चित्तशुद्धि समाजनुग्रहीत परमशिव भक्तिभावित एव परमशिवभक्तिभावित एवं मुमुक्षुः श्रुतिसारेभ्यः शिवाविधेयं परं ब्रह्म विदित्वा तदुपासीत इति ज्ञानोपासना विधिरुपपन्नः। अत्र शिवोपपदग्रहणं विरूपाक्षस्य ब्रह्मणः यस्मिन् मृत्युलाङ्गूलोपनिषत् अत्र वर्तते। ये खिलपाठे भी वर्तते। ऋग्वेदस्य महानारायणीये ऋतं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलं ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। तत्र विरूपाक्षस्य ब्रह्मणः परमविशुद्धिमङ्गलभाजनत्वात् मुमुक्षूणाम् उपासनैकविषयत्वद्योतनार्थम्। तथा अथर्वशिखायां शिव एको ध्येयः शिवः शिवंकर समर्थम शिवंकर सर्वमन्यत परित्यज्य ध्येयः शिवंकर सर्वमन्यत शिव एको ध्येयः शिवंकरः शिवं कल्याणं करोतीति शिवंकरः तद्व्यतिरिक्तं सर्वम् अन्यत् परित्यज्य शिव एव एको ध्येयः इति श्रूयते। शिवशब्दवाच्यस्य वस्तुना एव ध्येयत्वम् इति। अन्यथा कथं संसारनिवृत्तिः निरस्त समस्त दोष कलंक ये शिवः अथर्ववेदे भी वर्तते। अथर्वोपनिषद मांडुक्योपनिषदे भी वर्तते।
अलक्षणमचिन्त्यम् अव्यपदेश्यम् एकात्म प्रत्ययसारं शान्तं शिवम् अद्वैतं यच्चतुर्थं मन्यन्ते स शिवा स विज्ञेयः। किन्तु तत्र विज्ञेयः इति पदम् आगच्छति, ध्येयः इति पदं नास्ति। अन्यथा कथं संसारनिवृत्तिः सर्वनिरस्तसमस्तदोषकलङ्कनिरतिशयमङ्गलधारत्वं हि शिवत्वं तद्विज्ञानान्मोक्षरूपं फलमुच्यते। तत्र विज्ञानं तद्विज्ञानात् टिप्पण्यां तद्विज्ञानार्थम् इति उपरि लिखितं, किन्तु टिप्पण्यां किमपि नास्ति। तद्विज्ञानार्थं विज्ञानात् मोक्षस्वरूपं मोक्षरूपं फलमुच्यते। यदा चनोवदाकाशं वेष्टयिष्यन्ति मानवाः तदा शिवमविज्ञाय। अस्माकं पाठः तदा देवमविज्ञाय। तत्र देवशिव इति एक एव वर्तते। तदा शिवमविज्ञाय दुःखस्यान्तो भविष्यति इति शिव एको ध्येयः शिवशङ्करः सर्वमन्यत् परित्यज्य इति शिवव्यतिरिक्तस्य मुमुक्षूणां ध्येयत्वं परिसङ्ख्यायते। परिसङ्ख्यायते नाम व्यावर्त्यते। एवं तत्त्वेन व्यावर्त्यते, तद्रूपेण तत् स्यात्, किन्तु तदतिरिक्तत्वेन यदि चेत् तर्हि व्यावर्तनमेव कार्। अतः शिव एव परं ब्रह्म मोक्षकामैः ध्यातव्यो ज्ञातव्यश्चेति। अतस्तात्पर्यलिङ्गसमन्वयेन ब्रह्मपरा वेदान्ता तदुपासनपराश्च इति अविरोधः। समन्वयाधिकारिणः ये अतीव उपासना समुच्चिशीषवः भवन्ति। श्रवणमननसम्पन्नज्ञाना विना भूतं इत्यर्थः। सर्वान् कामान् इत्यादिना वेदान्तानाम् उदाहरणेषु उपासनाविधिषु तात्पर्यलिङ्गसद्भावं पूर्वोक्तदृढीकरणाय स्मारयित्वा तात्पर्यलिङ्गसद्भावात् ब्रह्मपरेषु वेदान्तेषु उपासनाविधिरपि उपपन्ना इत्युपसंहरणम्। ये अपि इत्यनेन ब्रह्मपरेषु वेदान्तेषु उपासनाविधिरपि उपपन्ना इति उपसंहरन् उपासनाविधौ यावदुक्तविशेषणविशिष्टम् अधिकारिणं दर्शयति अत इत्यादि। ज्ञानोपासनाविधिरित्यस्य पूर्वज्ञानाविना भूतोपासनाविधिरित्यर्थः। सर्वत्रोपासनस्य श्रवणमनन संपन्न ज्ञानाविना भावोक्तिरुपासनाविधि अपेक्षित ज्ञानोदुपत्त्यर्थे श्रवणे मनने च ततः प्राप्तिसंभवेन तस्य विधि अनपेक्षा सूचनार्था। शिवाभिधेयं परं ब्रह्म इति भाष्यकृता शिवोपपदग्रहणं कृतम्। एवमेव प्रायः पूर्वोत्तरग्रन्थेषु अपि क्रियते। तस्य तात्पर्यं स्वपदानि च वर्ण्यन्त इति भाष्यलक्षणानुसारेण। पदानि यत् वर्ण्यन्ति यत्र वर्ण्यन्ते पुनः तत्र पदानि यत्र वर्ण्यन्ते भाष्यलक्षणं किं वर्तते? सूत्रार्थो वर्णते यत्र वै सूत्रानुसारिभिः स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यम्। सूत्रार्थो वर्णते यत्र पदं वर्णानुसारिभिः वर्णं पदैः सूत्रानुसारिभिः। पदैः सूत्रार्थो वर्णते यत्र पदैः सूत्रानुसारिभिः स्वपदानि तो स्वपदानि च वर्ण्यन्त इति भाष्यलक्षणानुसारेण स्वयमेव दर्शयति। अत्र इति संसारमूलमलोच्छेदरूपा परमविशुद्धिः सत्यसङ्कल्पत्वादि मङ्गल्यगुणवत्वं च मोक्षुणा प्रेप्सितं तदुभयम् अपि शिवपदार्थ इति वायुसंहितावचनोदाहरणेन दर्शितः। ये वायवी संहिता तो शिवपुराणे वर्तते। अतस्तत्क्रतुन्यायेन मुमुक्षोः शिव एव उपास्य
इति द्योतनार्थ सर्वत्र शिवोपपदग्रहणं क्रियत इत्यर्थः। मुमुक्षोः सकलेतर देवतापरित्यागेन शिव एव उपास्य इत्यत्र श्रुतिमुदाहरति तथा इति तथा भूतस्य शिवस्योपासनां विना मुक्तिर्न संभवति इत्याह अन्यथा इति तत्र श्रुतिमुदाहरति यद इति यद इत्यर्थः। अतः शिवोपासनां विना मुक्त्यसंभवात् अन्यत्र मुमुक्षुप्रीप्सितस्य शिवत्वं नित्यसिद्धस्याभावात् च सकलेतरपरित्यागेन मुमुक्षुभिः शिव एव ध्येयः यदि प्रतिपादयन्ति अर्थर्वशिखा श्रुति उपपन्नार्थे इत्याह शिव एकः। अतः शिव एव परं ब्रह्म मोक्षकामयीर् ध्यातव्यो ज्ञातव्यश्च इति। ततस्तात्पर्यलिङ्गसमन्वयेन ब्रह्मपरा वेदान्ता तदुपासनपराश्च इति अविरोधः। अत्र समन्वयाधिकरणे समन्वयः नाम ब्रह्मपरा वेदान्ता तदुपासना विधिपराश्च इति अनयोरेव समन्वयः स्वीकृतं श्रीकण्ठाचार्य। अतः शिवोपासनां विना मुक्त्यसंभवात् अन्यत्र मोक्षप्रीप्सितस्य शिवत्वस्य नित्यसिद्धस्य अभावात् च सकलेतरपरित्यागेन मोक्षभिः शिव एव ध्येय इति प्रतिपादयन्ति अथर्वशिरा श्रुतिरुत्पन्नार्थो अर्थे इत्याह शिव एकः। अतः मोक्षकामयिः शिव एव ध्यातव्यः साक्षात् कर्तव्यश्च इति युक्तम् इत्याह। अतः शिव इति परमप्रकृतिम् उपसंहरति अत इति। समन्वयाधिकरणम् एतावता अस्माभिः अधीतम्। अस्य प्रथमोऽध्यायः अस्माभिः तथैव तत्त्वसमन्वयात् आनन्दतीर्थमते तु शब्द एव अर्थे तत्तु विष्णुवाक्यं ब्रह्म एव समन्वयात् समीचीनोपगमात् उपक्रमादि तात्पर्यलिङ्गात् शास्त्रयोनिः न रुद्राट् इत्यर्थः। भगवत्पादमध्ये पूर्वसूत्रेण ब्रह्मणः शास्त्रैकगम्यत्वम् अभ्युदायि तदसाधु शास्त्रस्य अन्यपरत्वात् इत्याक्षिप्य इदं सूत्रम् अवतारयति तत्त्वसमन्वयात् तु शब्दः पूर्वपक्षं व्यावर्तयति। तत् सर्वज्ञं सर्वशक्ति जगदुपत्ति लय कारणं ब्रह्म समन्वयात् सर्ववेदान्तवाक्यानां तात्पर्येणैव ब्रह्मणप्रतिपादकत्वेन समनुगमात् शास्त्रैकगम्यत्वे गम्यम् एव भवति इति सूत्रार्थः। अत्र सर्वे वेदान्ता विषयः ते किं कर्मशेष कर्तादिपरा उत नित्यसिद्ध ब्रह्मपरा वा इति संदेहे अहेयान् उपादेय सिद्ध ब्रह्मपरत्वे निष्प्रयोजनत्व सापेक्षत्व प्रसंगात् कर्मशेष कर्तादिपरा एव इति पूर्वः पक्षः। सिद्धान्तस्तु वेदान्तवाक्यानां भिन्न प्रकरणस्थानां विधिविदुराणां तत्त्वमस्यादीनां बहुलमुपलब्धेः अनर्थनिवृत्तिप्रयोजनस्य संभवात् रूपादिहीनस्य ब्रह्मणः प्रमाणान्तरागम्यत्वेन तदुपरिपादकवेदान्तानां सापेक्षत्वा संभवात् सम्यक्तात्पर्यवत्वेन वेदान्तानां ब्रह्मणि सम्बन्धात् च उपक्रमादि षड्विधतात्पर्यलिङ्गैः सर्वैः वेदान्ताः नित्यसिद्ध ब्रह्मपरा एव न कर्त्रादिपरा कर्मशेषक कर्त्रादिपरा अत्र न कर्तृपरा इति प्रथमवर्णकम् अथवा पूर्वसूत्रेण ब्रह्मणो वेदान्तवेद्यत्वं समर्थितम्। विधिद्वारा अङ्गीकुर्वत एकदेशिनो मतं प्रसङ्गात् आक्षिप्य इदं सूत्रं प्रवृत्तं। तत्र वेदान्ताः उपासनाविधिविषयतया वेदान्ता उपासनाविधिविषयतया ब्रह्म समर्वयन्ति उत साक्षात् इति संदेहे प्रवृत्त्यादि लिङ्गाभावेन सिद्धे वस्तुनि प्रक्तिग्रहाः संभवात् प्रवृत्तिनिवृत्तिपरस्यैव शास्त्रत्वेन सिद्धपरत्वे तत्त्वायोगाच्च उपासना विधि शेषतया एव वेदान्ताः ब्रह्म समर्पयन्ति न साक्षात् इति पूर्वः पक्षः।
ये उपासना विधि विशेष तया एव वेदान्ता ब्रह्म समर्थयन्ति इति पूर्वपक्षः। स ये शाङ्कराद्वैते यः पूर्वपक्षः स एव अत्र तेभ्यः श्रीकण्ठाचार्येण प्रतिपादितम्। सिद्धान्तस्तु प्रवृत्तिनिवृत्ति एव लिङ्गम् इति निर्बन्धाभावात् पुत्रस्ते जातः इत्यादि लौकिकवाक्येषु हर्षलिङ्गेनापि हर्षादिलिङ्गेनापि शक्तिग्रहसम्भवात् इतशासनात् वेदान्तानां शास्त्रत्वोपपत्तेः तात्पर्यत्वेन तेषां ब्रह्मणि समन्वयात् साक्षादेव वेदान्ता ब्रह्म समर्पयन्ति इति। श्रीकण्ठमतस्य पुत्रस्ते जातः इत्यादि सिद्धार्थेषु वाक्येषु सम्बन्धग्रहणदर्शनात् सिद्धार्थेऽपि व्युत्पत्तिसम्भवात्। तत्र शब्दस्य प्रामाण्याभावात् अनुमानेन अस्य जगतः एककर्तृत्व साधना योगात् व्याप्तिबलेन कर्मवश्यात्वादीनां कर्तरिप्राप्तेश्च ब्रह्मण अनुमान अगम्यत्वात् वेदान्तवाक्यानां तात्पर्यलिङ्गसमन्वयेन ब्रह्मबोधन समर्थत्वाच्च सविधो यदि इत्यादि वाक्यानां पंचप्रयाज विधायकत्वात् अनुष्ठानक्रम विधायक स्वरूपो भयपरत्वात् वेदान्तवाक्यानाम् उपासनारूप ब्रह्मज्ञानबोधक ब्रह्मप्रमापकत्व योः अभ्युपगमस्य न्यायत्वात् च वेदान्तवाक्यानां ब्रह्मबोधकत्वं युक्तम् एव इति। रामानुजमते यद्यपि प्रमाणान्तर अगोचरं ब्रह्म तथापि ब्रह्मणः प्रवृत्तिनिवृत्तिरूपत्वाभावेन प्रयोजनरूपत्वाभावात् शास्त्रप्रमाणकत्वं न संभवति इति आशंकायाम् इदमारभ्यते तत्त्वसमन्वयात्। ये शास्त्र प्रामाणकत्व शास्त्र प्रमाणकत्वाभावः निरसितुं ये समन्वयादि सूत्रं प्रवृत्तम्। तु शब्दः प्रसक्ताम् आकांक्षाम् आशंकां निवर्तयति। तत् शास्त्र प्रमाणकत्वं समन्वयात् परमपुरुषार्थतया अन्वयः समन्वयः। परमपुरुषार्थभूतस्यैव ब्रह्मणो विधेय ध्येयतया अन्वयात्। परमपुरुषार्थ मोक्ष एव तावत्। यदो परमपुरुषार्थः कैङ्कर्यादिकं वैकुण्ठगमनं वा रामानुजाचार्येण अपि परम आत्यन्तिकपुरुषार्थः परमपुरुषार्थ इति मोक्ष एव स्वीकुर्वन्ति न वा? अस्ति एव आचार्य कैङ्कर्यरूपो मोक्षः तत्र गृह्यते तवास्मीति च याचते इत्यादि वाक्यशास्त्रात्। इति अध्याहारः। सर्वत्र सर्वाणि वेदान्तवाक्यानि विषयः। अत्र वेदान्तवाक्यानां प्रवृत्तिनिवृत्तिरूपप्रयोजनविधुरत्वात् वेदान्तवाक्यानां प्रवृत्तिनिवृत्तिरूपप्रयोजनविधुरत्वात् ध्यानावधिशेषत्वेपि ध्येयविशेषत्वरूपसमर्पणमात्रपर्यवसानात् स्वातन्त्र्येपि बालातुरादि उपच्छन्दन वाक्यवत् ज्ञानमात्रेणैव पुरुषार्थपर्यन्तता सिद्धिश्च परिनिष्पन्न वस्तु सत्यतागोचरत्वाभावात् ब्रह्मणः शास्त्रप्रमाणकत्वं न संभवति इति पूर्वापक्षः। सिद्धान्तस्तु अध्यापनाद्युपपत्ते पुरुषार्थपर्यवसानस्य अपेक्षितत्वात् प्रेक्षावदधिकार्यस्य शास्त्रार्थसदभावाभावनिश्चये सति पुरुषार्थपर्यवसान अनुपपत्तेः तदुपपत्त्यर्थं प्रवर्तकवाक्यानाम् इव वेदान्तवाक्यानाम् अपि अर्थसदभावे प्रामाण्यम् अङ्गीकार्यम् एव इत्यतः।
यतो वा इमानि भूतानि जायन्त इत्यादि वाक्यं निखिल जगदैककारणं निरस्तनिखिलदोषगन्धं सार्वज्ञसत्यसङ्कल्पत्वादि अनंत कल्याणगुणकर अनवधिक अतिशयानन्दं ब्रह्म अस्ति इति बोधयति इति सिद्धम्। अतः ब्रह्मणः शास्त्रप्रमाणकत्वे न काप्य अनुपपत्तिः। तो श्री वैष्णवेभ्यः ये अथवा अतीव संक्षेपः वर्तते। तेषाम् अत्र ब्रह्मणः प्रवृत्ति अभावात् प्रवृत्ति अभावात् ब्रह्मणः विरिगोचर शास्त्रैकम्यत्वं नास्ति। शास्त्रप्रमाण्याभावः अत्र युक्तिः बहुभिः तत्र निरसितम्। अन्येषामपि मध्वादीनाम् अत्र संक्षेपः परिशिष्टे दत्तम्। इतः प्रथमाध्यायस्य केवलं श्रीकण्ठी टीकाम् एव अवलोकयिष्यामः। यतो यस्य शिवार्गमणिदीपिका बहु विस्तीर्णा भवति, तत्र पौर्वापर्यं मनसि निधाय एव किमपि अग्रे सरतुं शक्यते। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थावभासिने। हरि नारायण। प्रणम्यन्ते स्वामीचरण।